श्रीगुरुभ्यो नमः। अथात्सन्धिः। इको यणचि इकस्थाने यण् स्यात् अचि संहितायां विषये सुधि उपास्य इति स्थिते तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेणाव्यवहितस्य पूर्वस्य बोध्यं स्थानेन्तरतमः प्रसंगे सति सदृशतम आदेशः स्यात् सुधय उपास्य इति जाते अनचि च अचः परस्य यरोद्विवास्तो न त्वचि इति धकारस्य द्वित्वेन सुधय उपास्य इति जाते झलां झसि स्पष्टम् इति पूर्वधकारस्य दकारः संयोगान्तस्य लोपः संयोगान्तं यत्पदं तदन्तस्य लोपः स्यात् अलोन्त्यस्य षष्ठी निर्दिष्टस्यान्त्यस्याल आदेशः स्यात् इति यलोपे प्राप्ते यणः प्रतिषेधो वाच्यः इति वार्तिकं शुद्ध्युपास्यः मध्वरिः धात्रंशः लाकृतिः एचो यवायावः एचः क्रमात् ऐ औ आय आव एते स्युरचि यथा संख्यमनुदेशः समानां समसंबन्धे विधिर्यथा संख्यं स्यात् हरये विष्णवे नायकः पावकः वान्तो यि प्रत्यये यकारादौ प्रत्यये परे औदौ तोः औ आव एतौ स्तः गव्यं नाव्यम् अध्वपरिमाणे च इति वार्तिकं गव्यूतिः अदेङ्गुणः अत एं च गुणसंज्ञः स्यात् तपरस्तत्कालस्य तः परो यस्मात् स च तात्परश्चोच्चार्यमाणसमकालस्यैव संज्ञा स्यात् आद्गुणः अवर्णादचि परे पूर्वपरयोरेको गुण आदेशः स्यात् उपेन्द्रः गङ्गोदकम् उपदेशे जनुनासिकैत् उपदेशेऽनुनासिको जित् संज्ञा स्यात् प्रतिज्ञानुनासिक्याः पाणिनीयाः लण्सूत्रस्था वर्णेन सहोच्चार्यमाणो रेफोरलयोः संज्ञा उरण्रपरः ऋ इति त्रिंशतः संज्ञेत्युक्तं तत्स्थाने योऽणसरपरः सन्नेव प्रवर्तते कृष्णर्धिः तवल्कारः लोपशाकल्यस्य अवर्णपूर्वयोः पदान्तयोर्यवयोर्लोपो वाशिपरे पूर्वत्रासिद्धं सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रमसिद्धं हर इह हरयिः विष्ण इह विष्णविः वृद्धिरादैच् आदैच्च वृद्धिसंज्ञः स्यात् वृद्धिरेचि आदेचि परे वृद्धिरेकादेशः स्यात् गुणापवादः कृष्णैकत्वं गङ्गौघः देवैश्वर्यं कृष्णौत्कण्ठ्यम् एत्येधत्यूट्सु अवर्णादेजाद्योरेत्येधत्योरूढि च परे वृद्धिरेकादेशः स्यात् उपैति उपैधते पृष्ठौहः एजाद्योः किम् उपेतः मा भवान् प्रेदिधत् अक्षादोहिन्यामुपसङ्ख्यानम् इति वार्तिकम् अक्षौहिणी सेना प्रादुहोढोढ्येषैष्येषु इति वार्तिकं प्रौहः प्रौढः प्रौढिः प्रैषः प्रैष्यः ऋते च तृतीया समासे इति वार्तिकं सुखेन ऋतः सुखार्तः तृतीयेति किं परमर्थः प्रवत्सतरकम्बलवसनार्णदशानां वृणे इति वार्तिकं प्रार्णं
वत्सतरार्णम् इत्यादि उपसर्गाः क्रियायोगे प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः। प्रपरा अपसम् अनु अव निस् निर् दुस् दुर् वि आङ् नि अधि अपि अति सु उत् अभि प्रति परि उप एते प्रादयः। भूवादयो धातवः क्रियावाचिनो भ्वादयो धातुसंज्ञाः स्युः। उपसर्गादृति धातौ अवर्णान्तादुपसर्गाद्रिकारादौ धातौ परे वृद्धिरेकादेशः स्यात्। प्रार्च्छति एङि पररूपम् आदुपसर्गादेङादौ धातौ पररूपमेकादेशः स्यात्। प्रेजते उपोषति अचोन्त्यादिटि अचां मध्ये योऽन्त्यः स आदिर्यस्य तट्टिसंज्ञं स्यात्। शकन्ध्वादिषु पररूपं वाच्यम् इति वार्तिकं तच्चटेः शकन्धुः कर्कन्धुः मनीषा आकृतिगणोऽयं मार्तण्डः। ओमाङ्गोश्च ओमियाङ्गि चात्परे पररूपमेकादेशः स्यात्। शिवायों नमः शिव एहि अन्तादिवच्च योऽयमेकादेशः स पूर्वस्यान्तवत्परस्यादिवत् शिवेहि। अकस्सवर्णे दीर्घः अकस्सवर्णे चिपरे पूर्वपरयोर्दीर्घ एकादेशः स्यात्। दैत्यारिः श्रीशः विष्णुदयः होत्रीकारः। एङ्गः पदान्तादति पदान्तादेङ्गोति परे पूर्वरूपमेकादेशः स्यात्। हरेव विष्णोव सर्वत्र विभाषा गोः लोके वेदे चैगन्तस्य गोरति वा प्रकृतिभावः पदान्ते। गो अग्रं गोग्रम् एगन्तस्य किं चित्रग्वग्रं पदान्ते किं गोः। अनेकाल्शित् सर्वस्य इति प्राप्ते ङिच्च गिदनेकालप्यन्त्यस्यैव स्यात्। अवङ्स्फोटायनस्य पदान्ते ङन्तस्य गोरवं वाचि गवाग्रं गोग्रं पदान्ते किं गवि। इन्द्रे च गोरवं स्यादिन्द्रे गवेन्द्रः। दूराद्धूते च दूरात् सम्बोधने वाक्यस्य टेः प्लुतो वा एते चिप्रकृत्या स्युः। आगच्छ कृष्ण अत्र गौश्चरति ईदूदे द्विवचनं प्रगृह्यम् ईदूदे दन्तं द्विवचनं प्रगृह्यं स्यात्। हरि एतौ विष्णु इमौ गङ्गे अमु अदसोमात् अस्मात् पराविदूतौ प्रगृह्यौ स्तः। अमी ईशाः रामकृष्णावमु आसाते मात्किम् अमुकेऽत्र। चादयो सत्त्वे अद्रव्यार्थाश्चादयो निपाताः स्युः। प्रादयः एतेऽपि तथा निपात एकाजनान् एको निपात आङ् वर्जः प्रगृह्य स्यात्। इन्द्रः उमेशः वाक्यस्मरणयोर्हित आ एवं नु मन्यसे आ एवं किल तत् अन्यत्र गित आ ईषदुष्णम् ओष्णम् ओदन्तो निपातः प्रगृह्य स्यात्। अहो ईशाः सम्बुद्धौ शाकल्यस्येतावनार्षे सम्बुद्धिनिमित्तक ओकारो वा प्रगृह्यो वैदिके इतौ परे विष्णो इति विष्ण इति विष्णविति। मय उयो वो वा मयः परस्य उयो वो वाचि किं उक्तं किमु उक्तम्। इको सवर्णे शाकल्यस्य ह्रस्वश्च पदान्ता इको ह्रस्वा वास्युरसवर्णे च ह्रस्वविधि सामर्थ्यान्नस्वरसन्धिः। चक्रि अत्र चक्र्यत्र पदान्ता इति किं गौर्यौ। अचोरहाभ्यां द्वे
अचः पराभ्यां रेफहकाराभ्यां परस्य जरोद्वेवास्तः गौर्यौ न समासे इति वार्तिकं वाप्यश्वः ऋत्यकः ऋतिपरे पदान्ता अकः प्राग्वद्वा ब्रह्मर्षिः पदान्ता किम् आर्च्छत् इत्यट् सन्धिः।